नमस्सर्वेभ्यः। दशगणी प्रक्रियावर्गे समेषां स्वागतम्। अद्य प्रथमः पाठः अस्य प्रक्रमस्य। पीठिकारूपेण प्रक्रियायाः अध्ययनात् पूर्वम् अस्माभिः ज्ञातव्यानाम् अंशानां किञ्चित् पुनरावर्तनं कुर्मः। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। अत्र वर्गे प्रायः सर्वेपि पूर्वमपि वेबिनार् माध्यमस्य उपयोगं कृतवन्तः इति भावयामि। यदि न कृतं तर्हि a very brief instruction. Everybody is on mute by default. That is the webinar setting. So to participate or ask questions, so there are two ways. Ekam hastasya unnayanam kartum shakyate यदि प्रश्नाः सन्ति, अथवा questions इति यत्र भवति तत्र उट्टङ्क्य प्रेषयितुं शक्यते। उभयथापि शक्यं। कृपया पृच्छन्तु। यः कोऽपि सन्देहः अस्ति पृच्छन्तु। मध्ये कदाचित् स्थगयेयम् अथवा अन्ते प्रश्नानाम् अवकाशः भवति, अतः प्रष्टुमर्हन्ति। मङ्गलाचरणेन आरम्भं कुर्मः। व्याकरण अध्ययने One second. I just realized that a few people are not on the webinar who maybe don't know that they have to register for the webinar. Is it a possibility? I don't know. I mean, I saw the webinar. I think everybody who had filled in the form have also registered. 24 or 25. Bhuvaneshwari just logged in. Oh, okay. Now we are fine from here. We can start. Yeah. Okay. Thank you. So, व्याकरणशास्त्रस्य सामान्यं मङ्गलं, पाणिनेः नमस्कारः एवं मुनित्रयस्य नमस्कारः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयन्नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अयं प्रक्रमः विशिष्य मुक्तस्वाध्यायपीठस्य आचार्यसेतु पाठ्यक्रमे पञ्चमं पत्रं यदस्ति तत्र दशगणी प्रक्रिया इति यः भागः तदर्थं विशिष्य प्रचाल्यमानः अस्ति। तत्र अस्मिन् भागे ज्ञातव्याः विषयाः त्रेधा भवन्ति। धातूनां दशसु गणेषु प्रतिगणम् आदिमं धातुद्वयम् आश्रित्य इति पाठ्यक्रमः अस्ति। तेषाम् अतः आहत्य 20 धातवः भवन्ति। तेषां धातूनां दशसु लकारेषु रूपाणि ज्ञातव्यानि। रूपनिष्पादन प्रक्रिया धातोः आरभ्य लकारस्य योजनं कृत्वा तत्र प्रकृति प्रत्यययोः योजनेन कथम् अन्तिमस्य धातुरूपस्य निष्पत्तिः भवति इति प्रक्रिया ज्ञातव्या। सूत्रार्थः सिद्धान्तकौमुद्याः सः भागः अध्येतव्यः इति निर्दिश्यते। अतः तत्र सूत्राणां कौमुद्यनुसारेण अर्थः तत्र विशिष्टशास्त्रार्थविचारः अस्ति चेत् सोऽपि ज्ञातव्यः इति निर्दिश्यते। किन्तु वयं समयम् आश्रित्य यावच्छक्ति कुर्मः। पूर्वसिद्धतारूपेण मया गणेऽपि प्रेषितमासीत्, अतः प्रायः सर्वैः पूर्वसिद्धता कृता इति मन्ये। तत्र आदौ पाणिनीयव्याकरणस्य प्राथमिकं ज्ञानं निश्चयेन अपेक्ष्यते। व्याकरणं सूत्राणि, संज्ञासूत्राणि, परिभाषासूत्राणि, तेषां प्रयोगः, वर्णानां ज्ञानं, सवर्णादि संज्ञानां ज्ञानम्, इत्संज्ञा केषां वर्णानाम् इत्संज्ञा भवति, सूत्रस्य अर्थः सामान्यतः कथं ज्ञायते इत्येते अंशाः प्राथमिकरूपेण वा ज्ञातव्याः भवन्ति। एतदस्ति
संज्ञानां परिभाषाणां च पूर्णं ज्ञानं प्रथमवारं पठने न भवति। तत्र चिन्ता मास्तु, यतोहि यथा यथा वयम् अग्रे पठामः, यथा यथा तेषां सूत्राणाम् अप्लिकेशन् पुनः पुनः प्रयोगः क्रियते, तदा एव ज्ञायते। किन्तु प्राथमिकं ज्ञानं प्राप्य अग्रे गन्तव्यं भवति। एतत् सर्वमपि प्रथम अध्याये, तत्र तिङन्तप्रक्रियायां प्रथमाध्याये एतत् सर्वमपि पाठितमस्ति, तत् अधीतम् इति मन्ये। ततः द्वितीयः अध्यायः धातु लकार तिङ् प्रत्ययानां प्राथमिकं ज्ञानं। तदपि अत्यन्तं मुख्यं भवति, यतोहि वयम् इदानीं धातुरूपाणां निष्पत्तिं ज्ञातुं प्रयत्नं कुर्मः। तत्र धातुः नाम कः, लकाराः के, लकाराणां स्थाने विधीयमानाः तिङ् प्रत्ययाः के, तत्र तिङ् प्रत्ययेषु वचनव्यवस्था, पुरुषव्यवस्था, पदव्यवस्था कथं भवेत्, धातुपाठः नाम कः इत्यादि सर्वं ज्ञातव्यम्। तत्र द्वितीयाध्याये एतेषां सर्वेषामपि अंशानां उपलब्धिः भवति। तत्र संक्षेपरूपेण अस्य अध्यायस्य संक्षेपरूपेण यदस्ति तत् एकवारं परिशील्य वयम् अग्रे गच्छामः। कैश्चित् इदानीम् अचिराद् अधीतं स्यात्, कैश्चित् पूर्वम् अधीतं स्यात्, किन्तु एतद् ज्ञानं विना अग्रे गन्तुं न शक्यते इत्यतः आदौ एकवारं तत्सर्वं परिशील्य अग्रे गच्छामः। Another general instruction to everybody: if at any time you have logged into a webinar and you are unable to hear anything, you are able to see but the audio is not there, please log out and log in again. Usually that will solve the problem. Unless it is a problem on my side where everybody is not able to hear, that is different. But usually if the class seems to be going on and you are not able to hear, please log out once and log in again. That should usually solve the problem. अस्तु, इदानीं गच्छामः। धातुः, धातुरूपं ज्ञायते, तत्र धातुः नाम कः, धातुसंज्ञा सूत्रद्वयेन विधीयते अष्टाध्याय्यां। भुवादयो धातवः, सनाद्यन्ता धातवः इति। भुवादयो धातवः इत्यनेन धातुपाठे ये शब्दाः पठिताः क्रियावचनानां तेषां धातुसंज्ञा दीयते। धातुपाठे भू, एध, स्पर्ध इत्येवं क्रमेण धातूनां सूची विद्यते। कदाचित् अर्थसहितं भवति, भूसत्तायाम्, एधवृद्धौ, स्पर्धसङ्घर्षे इत्यादि, अथवा केवलानां धातूनाम् आवलिः। सः धातुपाठः, तत्र ये शब्दाः पठिताः, प्रायः 200 धातवः सन्ति, ते औपदेशिकाः अथवा अप्रत्ययान्ताः धातवः इति उच्यन्ते। तत्र पुनः 10 गणाः सन्ति, भ्वादि, अदादि इत्यादि क्रमेण। सनाद्यन्ता धातवः इत्यनेन तु सनादिप्रत्ययान्तानां शब्दानां धातुसंज्ञा विधीयते। एते धातवः आतिदेशिकाः अथवा प्रत्ययान्ताः धातवः इति उच्यन्ते। सन्नन्ताः, निजन्ताः, तेषां तु ज्ञानं सर्वेषां भवत्येव। अन्ये अपि तादृशाः प्रत्ययाः सन्ति। अस्मिन् प्रक्रमे सनाद्यन्तधातूनां रूपविषये अस्माभिः विशिष्य अध्ययनं न क्रियते, किन्तु ते अपि धातवः। यत्र तु पिपठिष इति भवति, पिपठिषति, पिपठिषतः, पिपठिषन्ति इति रूपाणि यथा अस्माभिः सामान्यधातूनां रूपाणि निष्पाद्यन्ते, सामान्यतः तेनैव क्रमेण सनाद्यन्तधातूनामपि रूपाणि भवन्ति। तेभ्यः धातुभ्यः विधीयमानाः प्रत्ययाः अष्टाध्याय्याः तृतीयाध्याये सन्ति। अष्टाध्याय्याः सामान्यं ज्ञानं सर्वेषां भवेत्। तत्र कुत्र किं पठ्यते इति ज्ञायते चेत् बहु लाभाय भवति। अष्टाध्याय्यां प्रत्ययाधिकारः अस्ति। तृतीयाध्याये प्रथमपादे प्रथमं सूत्रं भवति प्रत्ययः इति। ततः आरभ्य प्रत्ययाः उच्यन्ते।
व्याकरणशास्त्रे सप्तविधाः प्रत्ययाः सन्ति। तिङ् प्रत्ययाः, सुप्रत्ययाः, विकरणप्रत्ययाः, सनादिप्रत्ययाः, कृत् प्रत्ययाः, स्त्री प्रत्ययाः, तद्धितप्रत्ययाः इत्येवं सप्तविधाः प्रत्ययाः भवन्ति। तत्र सर्वेपि प्रत्ययाः 3 अध्यायेषु अष्टाध्याय्यां विधीयन्ते। सो तृतीय अध्यायस्य प्रथमसूत्रादारभ्य तत्र प्रत्ययः परश्च इत्येवं प्रत्ययाधिकारः आरभ्यते। सर्वे प्रत्ययाः तत्र दीयन्ते। तस्मिन् प्रत्ययाधिकारे तृतीयाध्याये पूर्णशः धातुभ्यः विधीयमानाः प्रत्ययाः भवन्ति। प्रातिपदिकेभ्यः विधीयमानाः सुप्रत्ययाः, स्त्रीप्रत्ययाः, तद्धितप्रत्ययाश्च चतुर्थाध्याये पञ्चमाध्याये भवन्ति। धातुभ्यः विधीयमानाः प्रत्ययाः तृतीयाध्याये सन्ति। तत्र 10 लकाराः अपि प्रत्ययाः। तत् प्रथमं ज्ञातव्यं। लकारः इत्युक्ते प्रत्ययः। यथा सु औ जस् इति सुप्रत्ययाः, तिप् तस् झि इत्यादि तिङ् प्रत्ययाः, एवं लट् लिट् इत्यादयः अपि प्रत्ययाः एव। सर्वेषु लकारः सामान्यतः अस्ति इत्यतः लकारः इति नाम भवति। 10 लकाराः प्रसिद्धाः सन्ति। वस्तुतः 10 लकाराः लट् लिट् लुट् लृट् लेट् लोट् लङ् लिङ् लुङ् लृङ् इति। तत्र लेट् लकारः वेदेषु एव उपयुज्यते। लोके लिङ् लकारः द्विविधः, विधिलिङ् आशीर्लिङ्। अतः तद्भेदमाश्रित्य लोके अपि 10 लकाराः इत्येव व्यवस्था भवति। तत्र लकाराणां विभागः एषः अंशः प्रक्रियायां विशिष्य टित् ङित् इत्यंशः बहु मुख्यः। लट् लिट् लुट् लृट् लेट् लोट् एते लकाराः टित् लकाराः। टकारस्य तत्र इत्संज्ञा भवति। लङ् लिङ् लुङ् लृङ् एते लकाराः ङित् लकाराः। तत्र ज्ञातुं किमपि नास्ति। तत्र लकारस्य नाम ज्ञायते चेत् टित्वा ङित्वा ज्ञायते। तदाधारेण प्रक्रियायां भेदः भवति इति स्मर्तव्यं भवति। कः लकारः अस्माभिः अधीयमानः अस्ति इति। अर्थाश्रयेण कालवाचकाः भाववाचकाः इति भेदः अस्ति। भूत भविष्यत् वर्तमानकालवाचकाः लकाराः, विद्यादि बोधकाः अन्ये लकाराः सन्ति। अनन्तरं अत्यन्तं मुख्यः विभागः अस्ति सार्वधातुकलकाराः आर्धधातुकलकाराः इति। लट् लोट् लङ् विधिलिङ् लेट् लकारम् अधुना त्यजामः, वेदेषु एव। लोके एते 4 लकाराः लट् लोट् लङ् विधिलिङ् इति सार्वधातुकलकाराः। अन्ये 6 लकाराः आर्धधातुकलकाराः। अत्यन्तं मुख्यतया ज्ञातव्यः अंशः, यतोहि प्रक्रियायाम् एतदाधारेण अपि भेदः भवति। लकार विधायकानि सूत्राणि सन्ति। प्रत्ययः परश्च आद्युदात्तश्च इति आदौ एव अधिकारः। प्रत्ययाः भवन्ति, ते परतः भवन्ति। सो धातुः अस्ति चेत् धातोः परः प्रत्ययः भवति। प्रातिपदिकम् अस्ति चेत् प्रातिपदिकात् परः प्रत्ययः भवति। स च प्रत्ययः आद्युदात्तः। प्रत्ययस्य आदिस्वरः उदात्तः भवति। सः स्वरविधानं पुनः वैदिकप्रयोगेषु बहु मुख्यं भवति। लोके तथा स्वरस्य भेदः न ज्ञायते इत्यतः त्यज्यते, किन्तु ते 3 अपि अधिकाराः आपञ्चमपरिसमाप्तेः पञ्चमाध्यायस्य समाप्तिपर्यन्तम् अधिकारः अस्ति। तत्र तृतीयाध्याये 91तमं सूत्रमस्ति धातोः इति। धातोः विधीयमानाः प्रत्ययाः आरभ्यन्ते। तत्र भूते इति अधिकारः। भूतकालार्थकाः प्रत्ययाः 3 लकाराः सन्ति। छन्दसि लिट् लकारः सामान्यभूते भवति। केवलं भूतकालः इत्यर्थे वेदेषु लिट् लकारः भवति। लुङ् लकारः सामान्यभूतकालार्थकः।
अनद्यतने लङ् अद्यतनं यत् न भवति तादृशं भूतं ह्यः अहम् अपठम् अद्य प्रातः अपाठिषम् अद्य इति वक्तुम् अद्य प्रातः यत् कृतं तत् कर्तुं तद् वक्तुं लुङ्लकारः एव उपयोक्तव्यः न तु लङ्लकारः इति नियमः अस्ति शास्त्रे अस्ति व्यावहारिकरूपेण सामान्यतः यदि लकाराणां प्रयोगः क्रियते तत्र लङ्लकारः एव क्रियते अन्येषां प्रयोगः काव्येषु एव दृश्यते इति स्थितिः अधुना अस्ति किन्तु वस्तुतः तत्र एवं न भवेत् लकारत्रयमस्ति विशिष्य अनद्यतनभूतकाले लङ्लकारः सामान्यभूते लुङ्लकारः परोक्ष अनद्यतनभूतकाले परोक्षं यः वदति तस्य अक्ष्णः परम् अहं न अपश्यं तादृशं बोधयितुं मया लिट् लकारः प्रयोक्तव्यः परोक्षे अनद्यतने लिट् इति नियमः एवं लुङ् अनद्यतने लङ् परोक्षे लिट् इति लकारविधायकं सूत्रम् प्रक्रियायाः आरम्भे फर्स्ट स्टेप ऑफ द प्रक्रिया इज दिस धातोः लकारः योजनीयः तत्र लकारविधायकं सूत्रं किम् इति स्मर्तव्यम् लुङ्लकारस्य सूत्रं लुङ् इत्येव सर्वेभ्यः धातुभ्यः लुङ्लकारं योजयितुम् एतदेव सूत्रम् यदि लङ्लकारः तत्र अनद्यतने लङ् यदि लिट् परोक्षे लिट् एवं एतत् सूत्रं निश्चयेन स्मर्तव्यं भवति एते त्रयः लकाराः भूतकालार्थकाः सन्ति ततः पुनः वर्तमाने लट् लट् लकारः वर्तमानकालिकः प्रारब्ध अपरिसमाप्तत्वं वर्तमानत्वम् इति उच्यते या क्रिया आरब्धा किन्तु न समाप्ता सा वर्तमानकालिकक्रिया तां बोधयितुं लट् लकारः भवति अतः लट् लकार विधायकं सूत्रमस्ति वर्तमाने लट् भविष्यत्काले लकारद्वयमस्ति लृट् शेषे च अनद्यतने लुट् तत्रापि सामान्य भविष्यति लृट् लकारः अहं पठिष्यामि कदा अद्य किञ्चित् कालानन्तरं श्वः अग्रिमवर्षे यदा कदापि भविष्यत्कालः लृट् लकारः अनद्यतने लुट् यत्र तु अहं पठितास्मि इति प्रयुज्यते तत्र अद्य न श्वः इति अर्थः बोध्यते एवं भविष्यत्काले लकारद्वयं ततः भाववाचक लकाराः विधि निमन्त्रण आमन्त्रण अधीष्ट संप्रश्न प्रार्थनेषु लिङ् इति लिङ् लकार विधायकं सूत्रम् लिङ् लकारः विधि लिङ् विधि इति सूत्रेण आरभ्यते इत्यतः एषः लकारः विधिलिङ् लकारः इत्युच्यते विद्यादिषु अर्थेषु विधेः आरभ्य प्रार्थना पर्यन्तम् सो फ्रम् एन् आर्डर् टु अ रिक्वेस्ट तत्र बहुधा अर्थः दीयते तेषु अर्थेषु लिङ् लकारस्य प्रयोगः क्रियते लोट् च समाने अर्थे समानेषु अर्थेषु लोट् लकारस्यापि प्रयोगः क्रियते अतः लोट् लकारः लिङ् लकारः च समानार्थकौ एतान् अर्थान् विहाय आशीरर्थे अपि उभयोः लकारयोः प्रयोगः क्रियते लिङ् लकारः लोट् लकारश्च आशीरर्थे प्रयुज्यते लोट् लकारः समानः इत्युक्ते विद्यादिषु अर्थेषु वा आशीर् अर्थे वा लोट् लकारः एक एव किन्तु विधिलिङ् लकारस्य आशीर्लिङ् लकारस्य भेदः अस्ति किं कृतः भेदः आर्धधातुकसंज्ञानिमित्तः लिङ्गाशिषि इति सूत्रेण आशीरर्थे विहितस्य लिङ् लकारस्य आर्धधातुकसंज्ञा विधीयते
विद्यादिषु अर्थेषु विहितः लिङ्लकारस्तु सार्वधातुकः। एवञ्च सर्वथा उभयोः लकारयोः रूपाणि भिद्यन्ते। यद्यपि उभयथापि लिङ् इति वदामः, रूपाणि तु सर्वथा भिन्नान्येव भवन्ति, विधिलिङ्लकारस्य आशीर्लिङ्लकारस्य च। एवं विधिलिङ् लोट् आशीर्लिङ् लृङ्लकारः लिङ् निमित्ते लृङ् क्रियातिपत्तौ भूते च इति सूत्रमस्ति। तत्र लकारविधाने लिङ् निमित्ते लृङ् क्रियातिपत्तौ इति सूत्रस्य उपयोगः सामान्यतः कर्तुं शक्यते। तत्र लिङ् निमित्तं नाम हेतुमद्भावः इत्युच्यते। सुवृष्टिश्चेदभविष्यत् सुभिक्षम् अभविष्यत्। वृष्टिः सुभिक्षस्य हेतुः। यदि वृष्टिः अभविष्यत् तदा सुभिक्षमपि अभविष्यत् इत्यत्र क्रियातिपत्तिः, क्रियायाः अतिपत्तिः। वृष्टिः नाभूत् सुभिक्षमपि नासीत् इति क्रियायाः अभावः लृङ्लकारेण बोध्यते। तत्र भूते भविष्यति उभयथापि लृङ्लकारः उपयुज्यते। इत्येवं दशानां लकाराणां विधायक सूत्राणि भवन्ति, सूत्राणि स्मर्तव्यानि भवन्ति। एतत्तु तस्यैव संक्षेपरूपेण अस्ति। कः अर्थः, का संज्ञा? सार्वधातुकः। यथा उक्तं चत्वारः लकाराः सार्वधातुकाः, लट् लङ् विधिलिङ् लोट्। अन्ये सर्वे लकाराः आर्धधातुकलकाराः। लकाराणां कालवाचकत्वं विद्यादिवाचकत्वम् अस्ति। तेन सह लकारस्य अर्थः त्रेधा भवितुम् अर्हति। कर्ता, कर्म अथवा भावः। एतदेव वयं प्रयोगः इति व्यवहरामः। कर्तरि प्रयोगः, कर्मणि प्रयोगः, भावे प्रयोगः। यत्र लकारेण कर्ता बोध्यते सः प्रयोगः कर्तरि प्रयोगः। यत्र लकारः कर्म रूपम् अर्थं बोधयति सः कर्मणि लकारः। धातुः सकर्मकः चेत् कर्तरि अथवा कर्मणि भवति। यत्र धातुः अकर्मकः तत्र कर्तरि अथवा भावे। भावः व्यापारः क्रिया इत्युच्यते। एवञ्च कर्तरि कर्मणि भावे लकाराः भवन्ति। कर्तरि रूपाणि भिन्नानि भवन्ति, भावकर्मणोः रूपाणि भिन्नानि। भावे कर्मणि रूपाणि समानानि। सो तत्र भेदः न भवति। भावे प्रयोगे केवलम् एकवचनान्तं, प्रथमपुरुषे एकवचनान्तमेव भवति। कर्मणि प्रयोगे सर्वे पुरुषाः सर्वाणि वचनानि भवन्ति इति भेदः अस्ति। किन्तु तद्विहाय रूपे अथवा रूपनिष्पत्तौ भेदः न भवति। किन्तु कर्तरि प्रयोगः, कर्तरि रूपाणि भिन्नानि, भावकर्मणोः रूपाणि भिन्नानि। अस्माभिः इदानीं कर्तरि रूपाणि एव अधीयन्ते। यत्र तिङन्तप्रक्रिया इति अस्माभिः इदानीम् अधीयते, दशसु लकारेषु कर्तरिप्रयोगरूपाणाम् एव निष्पत्तिः भवति। भावकर्मणोः सामान्यतः सर्वत्र यक् प्रत्ययः भवति अथवा अन्ये प्रत्ययाः भवन्ति। अतः तस्य निष्पत्तिः इदानीम् अस्माभिः अस्य प्रक्रमस्य अङ्गतया नाधीयते। दशसु लकारेषु 20 धातूनां कर्त्रर्थक प्रयोगाणां निष्पत्तिः अस्माभिः ज्ञास्यते। तिङ् प्रत्ययाः सन्ति। इदानीं किं जातं? धातुः अस्ति, धातोः लकारः विधीयते। तस्य लकारस्य लस्य इति अधिकारः। तत्र 18 प्रत्ययाः विधीयन्ते। तिप् तस्झि सिप् थस्थ मिब् वस्मस् त आतां झ थास् आथां ध्वम् इट् वहि महिङ् इति ति इत्यारभ्य ङकारपर्यन्तं तिङ् इति प्रत्याहारेण बोध्यमानाः 18 प्रत्ययाः। यदि इदं सूत्रं न कण्ठस्थीकृतम् अद्यैव कण्ठस्थीकरणीयम्। एतद्विना अग्रे गन्तुमेव न शक्यते। कः प्रत्ययः इति ज्ञातव्यमेव। अतः
तत्र अन्यत् किमपि नास्ति, प्रत्ययानाम् आवलिः। तिप् तस् झि, सिप् थस् थ, मिप् वस् मस्, त आताम् झ। अत्र दोषः अस्ति, अहं समीकरोमि। आताम्, थास् आथाम् ध्वम्। मध्यमपुरुषे महाप्राणः, प्रथमपुरुषे अल्पप्राणः। त आताम् झ, थास् आथाम् ध्वम्, इट् वहि महिङ् इति 18 प्रत्ययाः। तत्र आदौ लः परस्मैपदं, तङानौ आत्मनेपदम्। सामान्यतः लादेशाः परस्मैपदसंज्ञां प्राप्नुवन्ति। तङ्, त इत्यारभ्य ङकारपर्यन्तं 9 प्रत्ययाः आत्मनेपदसंज्ञां प्राप्नुवन्ति। अतः परिशेषात् एते 9 परस्मैपदप्रत्ययाः, एते 9 आत्मनेपदप्रत्ययाः। आत्मनेपदं परस्मैपदम् इति प्रत्ययस्य संज्ञा। तत्र पुनः तिङस्त्रीणि त्रीणि प्रथम मध्यम उत्तमाः। त्रीणि त्रीणि, सो प्रत्येकं त्रिकस्य प्रथमः मध्यमः उत्तमः इति संज्ञा दीयते। पुरुषः इति पाणिनिना नोच्यते। सामान्य व्यवहारे प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः इति व्यवहारः अस्ति उभयोः पदयोः। अतः परस्मैपदे प्रथम मध्यम उत्तमपुरुषाः एवं आत्मनेपदे प्रथम मध्यम उत्तमपुरुषाः भवन्ति। तानि एकवचन द्विवचन बहुवचनानि एकशः। तत्र पुनः वचनव्यवस्था क्रियते चेत् कोष्ठकं भवति। विभक्तिश्च इति सूत्रेण सर्वेषां तिङ् प्रत्ययानां विभक्तिसंज्ञा दीयते। यथा सुब्विभक्तिः एवं तिङ् विभक्तिः, सर्वेषामपि विभक्तिसंज्ञा अस्ति। धातवः ज्ञाताः, लकाराः ज्ञाताः, तिङ् प्रत्ययाः ज्ञाताः। तत्र कुत्र किं वचनं प्रयोक्तव्यं, कुत्र कः पुरुषः प्रयोक्तव्यः इति व्यवस्था अस्ति, सर्वैः ज्ञातव्यः। पदव्यवस्था इत्युक्ते आत्मनेपदप्रत्ययाः सन्ति, परस्मैपदप्रत्ययाः सन्ति। सर्वेभ्यः धातुभ्यः सर्वं भवति वा इति चेत् न। तत्र केभ्यश्चित् धातुभ्यः परस्मैपदप्रत्ययाः एव भवन्ति, केभ्यश्चित् धातुभ्यः आत्मनेपदप्रत्ययाः एव भवन्ति, केभ्यश्चित् धातुभ्यः उभये प्रत्ययाः भवन्ति। कस्मात् धातोः कः प्रत्ययः भवति इति धातुपाठाधारेण एव ज्ञातव्यम्, अन्यः कोऽपि मार्गः नास्ति। एतत्तु स्मर्तव्यं। धातोः अर्थस्य पदव्यवस्थायाः च कोऽपि सम्बन्धः नास्ति। So looking at a dhatu, it is impossible to tell which is the pada. So we can tell that only by looking at the dhatu patha. Dhatu patham pashyamah chet tatra धातोः पदं निर्दिश्यते। वस्तुतः यदि सस्वर धातुपाठः अस्ति तर्हि स्वरं दृष्ट्वा अपि पदं वक्तुं शक्यते, किन्तु अस्माभिः सस्वर धातुपाठः नोपयुज्यते इत्यतः तत्र धातुपाठं दृष्ट्वा अयमेव धातुपाठः, तत्र कः गणः, किं पदं, परस्मैपदी इत्युक्ते परस्मैपदप्रत्ययाः एव भवन्ति, आत्मनेपदी इत्युक्ते आत्मनेपदप्रत्ययाः एव, यदि उभयपदी तर्हि उभये प्रत्ययाः भवन्ति। तत्र स्वरम् आश्रित्य व्यवस्था अस्ति। इत्संज्ञकवर्णस्य स्वरम् आश्रित्य अथवा वर्णमेव आश्रित्य तानि सूत्राणि ज्ञातव्यानि, किन्तु प्रायोगिकरीत्या अस्माभिः धातोः पदस्य ज्ञानार्थं धातुपाठः एव आश्रयणीयः भवति। एवं धातुः लकारः, लकारस्य स्थाने तिङ् प्रत्ययः भवति। धातोः तिङ् प्रत्ययस्य च मध्ये केचन प्रत्ययाः भवन्ति, ते विकरणप्रत्ययाः। विकरणप्रत्ययाः द्विविधाः सन्ति, गणनिमित्ताः, लकारनिमित्ताः इति। सार्वधातुकलकारेषु गणनिमित्ताः प्रत्ययाः भवन्ति,
आर्धधातुकलकारेषु तत्तल्लकारस्य कश्चित् प्रत्ययः भवति। अत्र तस्य अध्यायस्य अन्तिमः अंशः सार्वधातुक आर्धधातुक संज्ञाः। सार्वधातुकम् आर्धधातुकम् इति व्याकरणस्य संज्ञा। तस्य एते द्वे संज्ञे अन्वर्थसंज्ञे न। बहुभिः पृच्छ्यते सार्वधातुकाः इत्युक्ते सर्वेभ्यः धातुभ्यः विधीयन्ते, आर्धधातुकाः इत्युक्ते केभ्यश्चिदेव धातुभ्यः विधीयन्ते इति न। तत्र केवलं संज्ञा एव। तत्र संज्ञायाः अर्थः इत्युक्ते सार्वधातुक इति शब्दस्य कोऽपि अर्थः नास्ति। न यथा वृद्धिः इत्यस्य वर्धनरूपः अर्थः व्याकरणशास्त्रे न स्वीक्रियते, एवं तत्र यौगिकः यः अर्थः सः नास्ति, शास्त्रविहितः एव अर्थः। सार्वधातुकम् आर्धधातुकम् इति पुनः प्रत्ययानां संज्ञा भवति। तिङ् षित् सार्वधातुकम्। तिङ् प्रत्ययाः सर्वेषु लकारेषु तिङ् प्रत्ययाः सार्वधातुकम् इति संज्ञां प्राप्नुवन्ति। एवं षित् प्रत्ययाः येषु प्रत्ययेषु शकारः इत् संज्ञकः अस्ति। यथा अत्र सन्ति श्यन्, श्नु, शप्, सर्वे षित् प्रत्ययाः सार्वधातुक प्रत्ययाः। शेषः आर्धधातुकम्। अन्ये सर्वे प्रत्ययाः यदि तिङ् न यदि षित् न तर्हि सः प्रत्ययः आर्धधातुकः भवति। एषा व्यवस्था धातुभ्यः विहितानां प्रत्ययानाम् एव। धातुभ्यः विहितेषु प्रत्ययेषु तिङ् प्रत्ययाः षित् प्रत्ययाश्च सार्वधातुकसंज्ञां प्राप्नुवन्ति। अन्ये सर्वेऽपि प्रत्ययाः आर्धधातुकसंज्ञां प्राप्नुवन्ति। लिट् च लिङाशिषि। लिट् लकारः आशीर्लिङ् लकारः च साक्षात् लकारः एव आर्धधातुकः। अतः तस्य लकारस्य आदेशभूताः तिङ् प्रत्ययाः अपि आर्धधातुकाः। एतत् लकारद्वयं विहाय सर्वेषु लकारेषु तिङ् प्रत्ययः सार्वधातुकः। विकरणः कदाचित् सार्वधातुकः कदाचित् आर्धधातुकः भवति। एतावन्तः अंशाः तत्र तिङन्तप्रक्रियायाः द्वितीयाध्याये पाठिताः। तत्र केऽपि प्रश्नाः सन्ति वा? Any fundamental doubts regarding this? Because this is the absolute basis on which we are going to build the Tinganta Prakriya. If there is even a single line in this file which you have not understood, you may not remember everything right now. By the end of the course, hopefully you will be able to remember all of this. But at least a conceptual understanding of what we are talking about is essential to proceed further. केऽपि प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु. You can either raise your hand or type in your questions. नास्ति? अस्ति तर्हि सर्वे सिद्धाः, अग्रे सरामः. अस्माभिः इदानीं के धातवः अध्येतव्याः? प्रिया भगिनी, प्रश्नः अस्ति वा? नमस्ते नमस्ते. लिङ् निमित्ते लृङ् क्रियातिपत्तौ. In that sutra, hetu hetumad bhave, that meaning, that how do we get ling nimitte there? What is the significance of that word ling? Why do we use that ling? वस्तुतः इदानीं ये अर्थाः उक्ताः विधि निमन्त्रण इत्यादि ते सामान्य अर्थाः. एतद्विहाय अन्येषु बहुषु अर्थेषु लकारस्य विधानम् अस्ति. तत्र हेतु हेतुमद्भावे अपि लिङ् लकारः विहितः अस्ति. So there is a different sutra which will give ling lakara in that artha, in the sense of hetu, where a cause for something is indicated by ling lakara. So that is being referenced to when he says ling nimitta. तत्र व्याख्यानतः अस्माभिः ज्ञायते तत्र हेतु हेतुमद्भावरूपः अर्थः विवक्षितः इति. अत्र पश्यतु 33156 हेतु हेतुमतोः लिङ् इत्यस्ति. सो लिङ् लकारः हेतु हेतुमत् इत्यर्थे विहितः अस्ति. तस्मिन् अर्थे एव
अग्रे लृङ्लकारः अपि दीयते यत्र क्रिया न भवति। क्रिया भवति चेत् तत्र लिङ्लकारः उपयुज्यते, यत्र तु क्रियायाः अतिपत्तिः भवति तत्र लृङ्लकारः भवति इति व्यवस्था। Thank you. विभक्ति संज्ञा सुप् तिङ् उभयोः भवति इति। विभक्तिः इति संज्ञा अस्माभिः सामान्यतः सुप्रत्ययानां विभक्तित्वेन व्यवहारः क्रियते, किन्तु तिङ् प्रत्ययानामपि वस्तुतः अत्रापि प्रथमा विभक्तिः, मध्यमा विभक्तिः, उत्तमा विभक्तिः इति व्यवहारः कर्तुं शक्यते। To avoid confusion, in Loka we use the term Purusha, but as I said, Panini himself doesn't use Purusha. He just says Vibhakti, because Vibhakti samgyam ashritya yani karyani bhavanti. Tani yatha suprattyayanam bhavanti, evam ting pratyayanam api bhavanti. यथा न विभक्तौ तुस्माः इति निषेधः अस्ति, इत्संज्ञा निषेधः। विभक्ति प्रत्ययेषु तवर्गवर्णानां सकारस्य मकारस्य च इत्संज्ञा न भवति। सुप्रत्ययेषु अपि न भवति, तिङ् प्रत्ययेषु अपि न भवति। विभक्ति संज्ञाम् आश्रित्य यानि कार्याणि क्रियन्ते उभयोः प्रत्ययोः भवन्ति इत्यर्थः। अस्तु, अग्रे गच्छामः। के धातवः अस्माभिः अध्येतव्याः। So atra ashtadhyayi.com is a website which we are going to be using extensively for this course. Asya adharenaiva asmabhiः अध्ययनं क्रियते, यतोहि व्याकरणशास्त्रं ये अध्येतुम् इच्छन्ति तेषां कृते सर्वविधं सौकर्यम् अत्र कल्पितमस्ति नीलेश महोदयेन। अतः सकार्तज्ञं तं स्मृत्वा अस्य उपयोगं कुर्मः। यदि भवद्भिः एतावता अस्य जालस्थानस्य उपयोगः न कृतः, कृपया कुर्वन्तु। Spend an hour on seeing what is there in ashtadhyayi.com. How do you navigate? How do you get to the different sutras, the vyakhyanas, and so on. Tatra, if you go to this ashtadhyayi.com/dhatu, tatra ashtadhyayi moola स्थानं गच्छामः चेत् तत्र सूत्रपाठः धातुपाठः इति विकल्पद्वयं भवति। तत्र धातुपाठं प्रविशामः चेत् सर्वेषां धातूनां सम्पूर्णः धातुपाठः अत्र अस्ति। सर्वे धातवः, अत्र प्रथमगणस्य धातुः धातुसंख्या भवति। एवमेव वयम् अधः गच्छामः चेत् दशमगणस्य अन्तिमः एषः धातुः। दशानां गणानां सर्वे धातवः अत्र सन्ति। धातूनां गणः पदं सकर्मकः वा अकर्मकः वा इति सेट् अनिट् एतत् सर्वमपि अत्र निर्दिश्यते। अस्माभिः एतस्य उपयोगः क्रियते। तत्र विशिष्य फिल्टर्स् इति भवति। तत्र गत्वा कस्टम् इति फिल्टर् अस्ति। तत्र MSP आचार्यसेतुः इत्येव तेन निर्मितं। तत् पश्यामः चेत् ये 20 धातवः अस्माभिः अधीयन्ते तेषाम् आवलिः लभ्यते। सो 1 1 1 2 प्रथमगणस्य धातुद्वयं, द्वितीयगणस्य धातुद्वयं, तृतीयगणस्य धातुद्वयम् इत्येवं 20 धातवः अत्र सन्ति। एते एव धातवः, एतेषां रूपाणि अस्माभिः अधीयन्ते। तत्र धातोः उपरि नोदनं कुर्मः चेत् धातोः 10 लकारेषु रूपाणि लभ्यन्ते। तत्र एकं रूपं पश्यामः चेत् तत्र प्रक्रिया अपि अत्र अस्ति, किन्तु एषा प्रक्रिया अस्माभिः कथं प्राप्यते इति अस्मिन् वर्गे वयम् अध्ययनं कुर्मः। यत्र कुत्रापि शङ्का अस्ति चेत् अत्र गत्वा शङ्का यदि अस्माभिः लिखितं सम्यक् वा इति द्रष्टुं शक्यते। तत्र अस्ति इति वयं त्यक्तुं न शक्नुमः, अस्माभिरेव परीक्षा लेखनीया इत्यतः। किन्तु तत् समीचीनं वा लिखितम् इति वेरिफै कर्तुम् अस्य उपयोगः कर्तुं शक्यते। तत्र यथा उक्तं फिल्टर्स्, कस्टम्, MSP आचार्यसेतुः। तत्र 20 धातूनाम् आवलिः अस्ति। भूसत्तायाम्, एधवृद्धौ इत्यादि। सो फिल्टर्स् तत्र गन्तव्यं। तत्र अध्ययने भागद्वयं भवति। प्रथमखण्डे प्रक्रियायाः अध्ययनं कुर्मः।
So the first part will be completely focused on deriving the forms. What are the steps to derive each form which is there? So dashasu lakareshu lakarakramena vimshatehe धातूनां रूपनिर्माणं कथम् इति तत्र सूत्रस्य विशेष्य प्राधान्यं न दीयते. सूत्रार्थः वर्ण्यते, तद्विना कार्यं न चलति, but we will not go very deep into understanding the sutra comprehensively. Focus will be on prakriya, on deriving the forms. द्वितीय खण्डः शास्त्रार्थः तत्र सिद्धान्तकौमुदीक्रमेण सूत्राणाम् अध्ययनं करणीयं, किन्तु अस्माकं समयः भवति वा इति न ज्ञायते, अतः मया तत् पाठ्यते एव इति प्रतिज्ञा न क्रियते. प्रथमः खण्डः निश्चयेन क्रियते, तदनन्तरं समयाधारेण यदि समयः शिष्यते, यदि अध्येतॄणाम् इच्छा विद्यते तर्हि पश्यामः. द्वितीयखण्डं पठितुं प्रयत्नं कुर्मः. तत्र अद्य भवद्भिः किं कर्तव्यम् इति वदामि. ततः पूर्वम् एतदपि वदामि, अस्मिन् प्रक्रमे प्रतिदिनं प्रतिवर्गं निश्चयेन भवद्भिः गृहकार्यम् अभ्यासः कर्तव्यः एव. So this is a practice intensive course. केवलम् अत्र श्रवणेन किमपि प्रयोजनं न भवति, because it is exactly like mathematics. You have to sit and you have to solve the sum and you have to get the answer. अतः प्रक्रिया कथं भवति, सूत्राणि कथं भवन्ति, तदपि विशिष्य नूतनसूत्राणि बहूनि अधीयन्ते इत्यतः अभ्यासः निश्चयेन कर्तव्यः. सप्ताहे दिनत्रये वर्गः भवति, अन्येषु दिनेषु भवद्भिः अभ्यासः क्रियते चेदेव अत्र पाठवं प्राप्तुं शक्यते. So please make sure you reserve some amount of time for practice, without which it is a waste basically, because the only way to get prakriya, to get a hold on prakriya, is repeated practice. It can be written, it can be oral. Ubhayam katham karaniyam iti agre vakshyami. Kintu tadrishtya abhyasah kriyate chedeva manasi sutrani tishtanti prakriyayaah kramah tishtati. अद्य किं कर्तव्यम् इति चेत् तत्र 20 धातवः दर्शिताः. तत्र अत्र यदस्ति the grey colored one, भू एध अद इति, तत् धातोः औपदेशिकं रूपं भवति. वस्तुतः धातुपाठे एवमेव भवति. भूसत्तायां एध वृद्धौ, तत्र ध इत्यत्र अकारस्य उपरि चन्द्रबिन्दुः अस्ति. अर्थः अनुनासिकः स्वरः. अनुनासिकः स्वरः चेत् किं भवति? What happens if it is अनुनासिका? इत्संज्ञा भवति. सम्यक्. उपदेशे अजनुनासिक इत् इत्यनेन इत्संज्ञा भवति. अन्यानि अपि सूत्राणि सन्ति. प्रथमाध्याये पठितं स्यात्. धातुषु इत्संज्ञां बोधयितुं त्रयाणां सूत्राणाम् उपयोगः भवति. हलन्त्यम्, उपदेशे अजनुनासिक इत्, आदिर्निटुडवः. एतेषां त्रयाणां सूत्राणाम् आधारेण इत्संज्ञकवर्णाः के, तेषां लोपः क्रियते चेत् किं शिष्यते? यथा भू इत्यत्र हलन्त्यम् इति न भवति, अन्ते हल्वर्णः नास्ति. यः ऊकारः सः अनुनासिकः नास्ति, अतः तस्यापि इत्संज्ञा न भवति. आदौ ञीटूडु एते न सन्ति, अतः भू इत्यत्र इत्संज्ञकवर्णः नास्ति. एध इत्यत्र अन्ते विद्यमानस्य अकारस्य उपदेशे अजनुनासिक इत् इति इत्संज्ञा लोपश्च भवति, एध इति शिष्यते. एवं सर्वेषां धातूनां, so for all the dhatus, apply the itsamnya sutras and see what remains after deleting the itsamnya. इत्संज्ञां कृत्वा इत्संज्ञकवर्णस्य लोपं कृत्वा किं शिष्यते इति प्रथमः भागः. द्वितीयः भागः, इदानीं सूत्रत्रयं पठामः. सूत्रत्रयस्य आधारेण किं भवति, किं परिवर्तनं भवति इत्यपि वक्तव्यं भवति. किं सूत्रत्रयं? प्रथमं सूत्रमस्ति धात्वादेः शः सः.
तत्र मया अस्मिन् वर्गे यत्र यत्र एतत् स्लैड् उपयुज्यते तस्य I will share these slides after the class. So you can use these slides. In all these slides, all sutras are always linked to ashtadhyayi.com. Tatra sutrasya arthaha bhavati. Atah kripaya tadupayujya sutram patamaha. Anantaram tasya bhavantah api patitva sutram samyak janantu. Tatra dhatvadehe shaha saha इति प्रथमं सूत्रम् अस्ति. सरलं सूत्रं धात्वादेः इति षष्ठी विभक्तिः, शः इति अपि षष्ठी विभक्तिः, सः इति प्रथमा विभक्तिः. शः शकारस्य स्थाने सकारः भवति, षष्ठी स्थाने योग. कीदृशः सः शकारः? धात्वादेः, धातोः आदौ शकारः अस्ति चेत्. तदापि कदा? उपदेशे. उपदेशे धातोः आदौ शकारः अस्ति चेत् तस्य सकारादेशः भवति. यथा उक्तम् अत्र एते, the one in grey is the औपदेशिक धातु. अत्र शणु इति पश्यामः. शणु इति उपदेशे धातुः, तस्य आदौ शकारः अस्ति. तस्य शकारस्य सकारादेशः क्रियते चेत् सन् सकारः भवति. अनेन सूत्रेण किमुच्यते? औपदेशिक अवस्थायां धातोः आदौ स्थितस्य शकारस्य सकारादेशः भवति. बहु सरलं सूत्रम्. अत्र बहूनि उदाहरणानि सन्ति. षच धातुः अस्ति चेत् सच, ष्टगे इत्यत्र स्तग्. बहु प्रसिद्धः ष्ठा धातुः, तिष्ठति इत्यत्र स्था इति धातुः, तस्य औपदेशिकं रूपं ष्ठा इति मूर्धन्य शकारः. तस्य अनेन सूत्रेण सकारः भवति. यदा सकारः भवति तदा ठकारस्यापि थकारः. वस्तुतः सः ठकारः ष्टुत्वेन प्राप्तः. So when there is sh, the th becomes th because of ष्टुत्वा. तत्र शकारस्य निवृत्तौ टवर्गवर्णस्यापि निवृत्तिः भवति, स्था इति भवति. इदं सूत्रमस्ति. अत्र अधः पश्यन्ति चेत् काशिकायाः कौमुद्याः धातोः आदेः शस्य सः स्यात्. बहु सरलं सूत्रम्. अस्य उपयोगः कुत्र कुत्र भवति? सो अत्र द्रष्टव्यं, यत्र कुत्रापि आदौ शिव, शुञ्, शीञ्, यत्र कुत्रापि आदौ शकारः अस्ति तत्र धात्वादेशः सः इत्यनेन शकारस्य सकारादेशः भवति. सो आदौ विद्यमानस्य शकारस्य सकारः इति सूत्रार्थः. द्वितीयं सूत्रमस्ति, अग्रिमं सूत्रं णो नः. सो धात्वादेः इति अनुवर्तते, उपदेशे इत्यपि अनुवर्तते. सो वेरी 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 सिमिलर. शः सः, शकारस्य स्थाने सकारः, अनेन सूत्रेण नकारस्य स्थाने नकारः धीयते. धातोः आदौ णकारः अस्ति चेत्, टवर्गपञ्चमः अस्ति चेत् तस्य स्थाने टवर्गपञ्चमः नकारः. सो णः इति षष्ठी, नः इति प्रथमा. सो औपदेशिक अवस्थायां धातोः आदौ स्थितस्य णकारस्य नकारादेशः भवति. सो णीञ् इत्यस्ति चेत् णकारस्य नी इति भवति. नु इत्यस्ति चेत् नु. एवम् अत्र कुत्र अस्ति? णुद इत्यस्ति. तत्र किं भवति इति द्रष्टव्यम्. अन्तिमं सूत्रमस्ति अस्मिन् क्रमे, इदितो नुम् धातोः इति. इदमपि बहु प्रसिद्धं सूत्रम्. इदितः धातोः नुम् आगमः भवति. सो इदित् धातुः, इदित् इत्युक्ते इत् इत् यस्य, तत्र प्रथमस्य इत् इत्यस्य ह्रस्व इकारः इत्यर्थः. इ इत्यस्मात् तपरकरणम्, अत् इत् इत्यादि. अत् इति ह्रस्वाकारः, एवं इत् इति ह्रस्व इकारः.
सः ह्रस्व इकारः यस्मिन् धातौ इत् संज्ञकः अस्ति। अर्थात् धातुपाठे कुत्रापि धातोः अन्ते यः अनुनासिकवर्णः अस्ति सः ह्रस्व इकारः अस्ति चेत्, चिति इत्यस्ति अत्र इत् इत् ह्रस्व इकारः इत्संज्ञकः अस्ति चेत् किं भवति? धातोः नुम् इति आगमः भवति। नुम् इत्युक्ते नकारागमः, स च आगमः मित् अस्ति। मिरचोन्त्यात् परः इति परिभाषा अधीता। अन्त्याद् अचः परः, अन्तिमः यः अच् तस्मात् परः नकारः भवति। उदाहरणम् अत्र अस्ति, वदि अभिवादनस्तुत्योः इति धातुः। तत्र वदि इत्यत्र इकारः अनुनासिकः इत्संज्ञकः, अतः किं भवति? नुमागमः कुत्र भवति? अन्त्याद् अच्, तस्य इकारस्य तस्य लोपः इत्यनेन लोपः भवति। So what we are left with is vad. Tatra yaha akarah tasmat paraha numagamaha. So we get vand, vand. Vand dhatoho mula rupam vadi. So tatra iditvat numagamaha bhavati. So wherever a dhatu is idit, we get a numagama. Etani त्रीणि कार्याणि अनैमित्तिक कार्याणि अथवा प्राकृतिक कार्याणि इति उच्यन्ते. They happen always. As long as a dhatu begins with sh or na, these two sutras will apply. There is no other condition. Anyat kimapi nimittam nasti. Kaha lakaraha, kaha pratyayah, kimapi napekshitam. Dhatuhu asti, tatra parivartanam bhavati. एवमेव अत्रापि इदितो नुम् धातुः, धातुः इदित् अस्ति चेत् इत्संज्ञां कृत्वा तस्य लोपं कृत्वा झटिति नुमागमः क्रियते। एवं कुत्र कुत्र एतेषाम् अवकाशः अस्ति? in the list of 20 dhatus, एतेषां त्रयाणां सूत्राणां प्रयोगं कृत्वा किं रूपं भवति? So you just 2 steps. First step is to remove the itsamya letters in all the dhatus. Second step is to see if we can apply any of these 3 sutras and what is the form you get, the 20 final forms that you get. So you have to start with the gray color, the original dhatu. Moola dhatu pathe yaha dhatuhu tataha arabhya adau itsamyaka varnanam lopam kritva tataha अनैमित्तिक कार्याणां धात्वादेशः सह णोनः इदितो नुम् धातोः एतेषां त्रयाणां सूत्राणां प्रयोगं कृत्वा किं रूपं लभ्यते इति लेखनीयम्. So you have to be ready with that list. Using that list, we will move ahead in the next class. प्रश्नाः सन्ति चेत् पृच्छन्तु, नो चेत् अत्र अद्यतनवर्गं समापयामः. अत्र एकः प्रश्नः अस्ति, पूर्वं यदि सुप् तिङ् उभयोः किं विभक्तिसंज्ञा अस्ति तर्हि विभक्त्यन्तं पदम् इत्येव वक्तुं शक्यते. किमर्थं सुप्तिङन्तं पदम् इति वक्तव्यम् इति? सुप्तिङन्तं पदम् इति लघु. If you count the number of matras, the number of matras you get in suptingantam padam is lesser than what you would get in vibhaktyantam padam, maybe. That is one reason. Tathapi prayaha vaktum shakyeta anyat kimopi adhuna na nyayat. Tingantam vibhaktyantam padam ubhayathapi samanam. किन्तु तत्र एतत्तु अस्ति, सुप्तिङन्तं पदम् इत्यत्र अन्तग्रहणं ज्ञापकत्वेन अस्माभिः उपयुज्यते. परिभाषेन्दुशेखरादिकं पश्यामः चेत् तत्र अन्तग्रहणं प्रत्ययग्रहणे संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इत्यस्य ज्ञापकत्वेन, अतः सुप्तिङ् इति प्रत्ययग्रहणं कृत्वा अन्तग्रहणं कृत्वा तत्र परिभाषां काञ्चित् बोधयति आचार्यः इत्यपि वक्तुं शक्यते. अन्ये केऽपि प्रश्नाः सन्ति? अस्तु तर्हि येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः.
वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अग्रिमः वर्गः सोमवासरे 8 वादने।